ओ मुक्तोपसृप्य व्यपदेशात् च तमेव अत्र प्राप्तव्यतया व्यपदेशात् मुक्तोपसृप्य मुक्तिः ज्ञानस्य उपायत्वम् और मोक्ष रूपस्य आत्मनः परमेश्वरस्य उपायत्वात् उक्तरीत्या मंत्रम् एतन् मंत्र प्रतिपाद्य प्राप्योपास्य योर एकावगमने अस्य मंत्रस्य प्राप्यः प्रतिपाद्य उभयोः ऐक्यावगमे सति अत्रत्यान् मुक्त प्राप्यत्व व्यपदेशात् तमेव धीरो विज्ञाय प्रज्ञां कुर्वीत ब्राह्मणः इति पदम् अत्र इत्यनेन तमेव धीरो एवकारेण अन्यव्यावर्तनं जातम्। शिव एको ध्येयः शिवशङ्करः सर्वमन्यत् परित्यज्य इति शुच्यन्त अधिकरणे सोऽन्नम् सो अन्यस्मिन् द्यौरिति मन्त्रात् पूर्वं तदेतत् सत्यम् अमृतम् इति ततः पश्चात् आनन्दरूपम् अमृतं यद् विभाति इति परमेश्वरे प्रयुक्तश्च तस्य सेतुरिव सेतुः परधीरस्य सेतुरिव तस्यायं प्रापयिता इति हि तदर्थः। एवं परमेश्वराद् अन्यत्वेन सिद्धोऽयं द्युभुवाधारो वायुः इति युक्तम्। स खलु अर्चिरादिमार्गे पर्वविशेषतया तत्प्राप्ति हेतु यद्यपि देवतान्तराणामपि तत्र पर्वत्वम् अस्ति तत्र ये पर्यन्तत्वं वा तत्र पर्वत्वमस्ति तत्र पर्वत्वम् अस्ति तथापि वायुना वै गौतमसूत्रेण अयञ्च लोकः परश्च लोकः सर्वाणि च भूतानि सन्दृप्तानि भवन्ति इति श्रुत्यन्तरे वायोः दिवादि आधारत्वप्रसिद्धे वायुरेव अयम् एवं यस्मिन् द्यौः पृथिवी च इत्यत्र अयञ्च लोकः परश्च लोकः वायुविषयश्रुत्यन्तरार्थ प्रतिज्ञां स्फुरीकर्तुम् एव सूत्रे लाघवार्थं दिवादि द्युभुवादि आयतनम् इति वक्तव्ये दिवादि आयतनम् इति वक्तव्ये द्युभुवादि आयतनम् इति युक्तं तत्र द्यु भू आदि आयतनम् इति विच्छेदः नास्ति किन्तु दिवादि आयतनम् इति तत्र आर्षः सूत्रे लाघवार्थं द्युभुवादि आयतनम् इति युक्तम्। एवं च सर्वाधारत्व प्रसिद्धेः परमेश्वर साधारण्ये अपि अर्चिरादिमार्ग पर्वभूत देवतांतर व्यवच्छेद हेतुत्वेन उपादानात् न पूर्व पक्ष हेतुत्वा संभव दोष शंकावकाशः यद्वा अर्चिरादि मार्ग पर्वभूत देवतांतर व्यवच्छेद हेतुत्वेन अर्चिरादि मार्गे यत् व्यवच्छेदः वर्तते दिवा इत्यादि वायु विषय श्रुत्यन् किं वर्तते अत्र वायोः द्युभुवाद्याय आधारत्वं प्रसिद्धम् परश्च लोकः गौतम अनेन अनेन लोकः परश्च लोकः सर्वाणि च भूतानि सन्त्रिविधानि भवन्ति वायुना सन्त्रिविधानि भवन्ति इति युक्ते ये द्युभुवादि आयतनम् इति उक्तम् एवं च सर्वाधारत्वप्रसिद्धेः परमेश्वरसाधारण्ये अपि अर्चिरादिमार्गपूर्व देवतान्तरव्यवच्छेद हेतुत्वोपादानात् न पूर्वपक्ष हेतुत्वा संभवदोष शंकावकाशः न पूर्वपक्ष हेत्वा पूर्वपक्ष हेतुना अत्र असंभव दोषः अत्र न भवति अर्चिरादि मार्ग सर्वभूत देवतांतर व्यवच्छेद हेतुत्वेन भाष्ये सर्वाधारत्व प्रसिद्धिः नोपन्यस्ता अमृतस्य येष सेतुः विदरणम् इति अनेनैव परमेश्वर परिग्रह शंकायाः इव तत्परिग्रह शंकायाः अविव्यवच्छेद सिद्धेः तेन हि सेतुवत् साक्षात् प्रापकत्वं लक्ष्यते
अमृतशेष सेतुः पुरा द्युभुवाद्यायतने वायोः प्रसङ्गः आसीत्। वायोः प्राणवायोरेव अमृतस्य एष सेतुः। अनेन सेतुवत् साक्षात् प्रापकत्वं वायोरेव भवति। संभवः तदनन्तर अंतरंग सादृश्य त्यागा योगात्। यद्यपि अर्चिरादि मार्ग प्रविष्टात् इति अधस्तन परमभावेन वायोः न संभवति, तथापि तत्पुरुषो मानवः स एनान् ब्रह्म गमयति इति श्रुतियुक्ता अमानव पुरुष भावेन संभवत्येव। अमानव पुरुषो हि वायोरेव रूप विशेषः। तत्पुरुषो अमानवः। ये मधुकुल्यां घृतकुल्यां पयकुल्यां तीर्त्वा तदनन्तरं भवति अमानवः। ये अमानवः तत्पुरुषो अमानवः। तो अमानवः वायव्य इति केषां कैश्चित् तु भाष्ये अमानवः इति तैजसः। यतोहि देवताः तेजः स्वरूपिणः भवन्ति। तत्र देवता तत्पुरुषो मानवः भवति तैजसः। किन्तु अत्र श्रुतियुक्त अमानव पुरुष भावेन अमानव पुरुषः वायोरेव रूप विशेषः। वायव्यात्मकः भवति, प्राणात्मकः भवति। बृहदारण्यके क्व पारीक्षिता अभवन् इति विद्यासहित अश्वमेधानुष्ठात्रीणां प्राप्यलोक प्रश्ने ब्रह्मांडादि विहित ब्रह्मांडात् बहिः एतेषां प्राप्यलोकम् अभिप्रेत्य तत्र ब्रह्मांडात् बहिः मक्षिकायाः तत्र उदाहरणं वर्तते। तद्गमनार्थं तद् यावती क्षुरस्य धारा अतीव सूक्ष्म ब्रह्मकटाहात् उपरि ब्रह्मकटाहस्य ऊर्ध्वभागे केवलम् एक आवरणं वर्तते। तच्च आवरणं कियत् सूक्ष्मं क्षुरस्य धारावत् अतीव सूक्ष्मम्। अंडकटाहवत् तत्र क्षुरस्य धारा तद् यावती क्षुरस्य धारा तावद्वा मक्षिकायाः पत्रम्। ये मक्षिका, ये साधारण मक्षिका भवति, मक्षी इति देशभाषायां तस्य पत्रं यावत् सूक्ष्मं भवति तावदेव तत्र किं भवति, तस्य तत्र ब्रह्माण्डात् बहिः एतेषां स्थितिर्भवति। ब्रह्माण्ड छिद्रम् उक्त्वा ये ब्रह्माण्ड मंडलं भित्त्वा, यथा प्रोक्तं ब्रह्माण्ड मंडलं भित्त्वा तत्र ब्रह्माण्ड मंडलयोः पिण्डाण्ड ब्रह्माण्डयोः तत्र यथा अस्माकं कृष्णिगर्भब्रह्माण्डः ब्रह्माण्डः कृष्णिगर्भब्रह्माण्डं भवति किं गोलकाकारः। तो तस्य उपरि क्षुरस्य धारावत् मक्षिकायाः पत्रवदतीव सूक्ष्मम् आवरणं भवति। तं भित्त्वा ब्रह्माण्डात् ब्रह्माण्ड छिद्रम् उक्त्वा तान् इन्द्रस्सुपर्णो भूत्वा वायवे प्रायच्छत तान् वायुरात्मनि धृत्वा तत्रागमत् यत्र अश्वमेधयाजिनो अभवन् इत्येवम् इव वै स वायुमेव प्रशंसे इति। तेन ब्रह्माण्ड छिद्र मार्गेण ये ब्रह्माण्ड छिद्रं मुक्त्वा हित्वा ब्रह्माण्ड आवरणं ब्रह्माण्ड छिद्रं भङ्क्त्वा य मुक्त्वा मा ततः अतीत्य परम्पारं गत्वा तान् इन्द्रः सुपर्णो भूत्वा, सुपर्णः गरुडवत्, इन्द्रः तत्र पक्षिराजः। यथा पौराणिकेषु किं वर्तते, पक्षिराजः गरुडः। तो पक्षिराजः यथा इन्द्रः वैनतेयः, स इन्द्र एव पक्षिराजः। वैदिके आख्याने इन्द्र एव सुपर्णः अर्थात ये गरुत्मान् गरुडः भूत्वा वायुमेव गरुडः भूत्वा वायवे प्रायच्छत। सतान् ब्रह्माण्ड कटाहं भित्त्वा ततः परम् इन्द्रः वायुमार्गेण तं नयति। वायुमार्गे तां प्रायच्छत नाम ताम वायुमार्गं दर्शयति। यतोहि ते वायुमार्गम् अनुसृत्य प्राणतन्तुम् अनुसृत्य ब्रह्माण्ड कटाहात् बहिर्गन्तुं शक्नुयुः। तत्र आगमवत् अत्र अश्वमेधयाजिनो अभवन्नित्येवम् इव वै स वायुमेव प्रशंसे।
तो तत्र ये अश्वमेधयाजिनः भवन्ति तेऽपि अनेनैव वर्तमना ब्रह्माण्डात् बहिर्निर्गच्छन्ति, अत एव स वायुमेव प्रशंसे। तेन ब्रह्माण्डछिद्रमार्गेण ब्रह्मांडाभिमानिना प्रजापतिना अश्वमेध चितिअग्निरूप सुपर्णतां प्राप्तेन। तो ये प्रजापति इंद्र अत्र अश्वमेध चितिअग्निरूप सुपर्णतां प्राप्तेन। अश्वमेधे चित्या चित्या अग्निरूप सुपर्णतां प्राप्तः प्रजापतिः और तेन समर्पितानां तेषां वायुरेव साक्षात् ब्रह्मांडात् बहिस्थितम्। अत्र ये नैरुक्तीय तो मंत्रमात्रं वर्तते। ब्राह्मणारण्ये ब्राह्मणेषु भवति, ब्राह्मणारण्ये आरण्यकेषु भवति मंत्ररहस्यम्। तो ये इंद्रः तान् इंद्रः सुपर्णो भूत्वा वायवे प्रायच्छत्। तो इंद्रः कः? स तु इंद्रः प्रजा सुवर्णतां प्राप्नोति प्रजापतिना अश्वमेधिक चिति अग्निरूप सुपर्णतां प्राप्तेन। सुपर्णः सुपर्णो भूत्वा पौराणिकेषु गरुडः भूत्वा आर्षे ब्राह्मणारण्यकेषु स तु सुपर्णतां सुपर्णतां प्राप्ताः सुपर्णात् सुपर्णतां प्राप्तेन समर्पितानां तेषां ये चिदग्निता तेषां वायुरेव साक्षात् ब्रह्माण्डात् बहिस्थितं परमाकाशरूपं लोकं प्रापयिता इति युक्तत्वात् एवं च साक्षात् परमेश्वर प्रापकत्ववर्णनेनैव देवतान्तर परिग्रह शङ्कायाः अपि विवच्छेद सिद्धेः। परमेश्वर प्रापकत्वं परमेश्वर विषयक ज्ञान प्रापकत्वम् इति उभयोः अभेदः अस्मिन् वर्तते इत्यस्य किम् अत्र पूर्वपक्षः प्रत्यवस्थितः। एतावता पूर्वपक्षस्य युक्तयः। एवम् उपक्रमोपसंहारैकम् ऐकमत्येन परमेश्वरस्य प्रापको वायुः मंत्रप्रतिपाद्य इति स्थिते तमेवैकं जानता इति अत्र परमेश्वरोपासनासु गत्यनुस्मरणसिद्धये साक्षात् परमेश्वर प्रापको वायुरेक एव अनुसन्धातव्यः न तु ततोऽधस्तनः। अत्र पुरावादिना एकवारं शङ्का कृतं वायोरेव तावत् ब्रह्मस्वरूपत्वं किं न स्यात्, ब्रह्मस्वरूपत्वे का हानिः। तो अत्र वायुरेक एव अनुसन्धातव्यः न तु ततो अधस्तनाः। तत् अधस्तनाः तत्र ब्रह्माण्डान्तरवर्तिनी वर्तिनः ये के जन सन्ति, ये लोकाः सन्ति तेषाम् आतिवाहिकाः इत्येवं परं योज्यम्। अधस्तनाः आतिवाहिका अतिवहन्ति इति आतिवाहिका इतरव्यवच्छेदस्य वायुव्यतिरिक्तानाम् आतिवाहिकत्वम् अत्र न स्वीक्रियते। इतरव्यवच्छेदकस्य सजातीय विषयत्वपरस्वारस्यत्वात् इतरव्यवच्छेदस्य सजातीय विषयत्व स्वारस्यात् अतैव ग्रहमेधीयेष्टौ श्रूयमाणस्य आज्यभागो यजति इति वाक्यस्य दार्शपूर्णमासिकाङ्गेषु सर्वेष्वप्यतिदेशतः प्राप्तेषु आज्यभागयोः अपि प्राप्तत्वेन तदविधायकत्वायोगात्। आज्य भाग व्यतिरिक्त व्यतिरिक्त अंगजात परिसंख्या रूपम इति गृहमेधीय अधिकरणोक्त पंचम पक्ष रीत्या तस्यां श्रुतत्वम् अग्नये सृष्टिकृते समबध्यति इति इत्यस्यापि संख्या तस्माद् इह लक्षणेन एकवतः आज्य भाग व्यतिरिक्ता अंगजात परिसंख्या रूपत्वम् आज्य भाग व्यतिरिक्त परिसंख्या रूपत्वम्
न तु अधस्तनाः आतिवाहिका इत्येवं परं युज्यम्। तमेवेकं जानथ अन्या वाचा विमुञ्चत इति प्रवर्तते। अच्छा, अत्र एवं च उपक्रमोपसंहारानुसारेण प्रतरणाधिकरण नयात् मध्यपाति पातिनी आत्मश्रुतिः अन्यावाचो विमुञ्चत इति उक्तिश्च नेतव्या। अधिकरणं वर्तते कौशितकी ब्राह्मणे। कथम्? आत्मशब्दो देहपरः आत्मा जीवे धृतौ देह इत्यभिधानकोशदर्शनात्। एवं च द्युभुवायायतनं प्रधानम् एकमेव युष्माकं देहं जानीध्वम् आत्मानमेकं जानीयात् आत्मानम् अन्यावाचो विमुञ्चत। तमात्मानम् इति वर्तते तावत् अन्यावाचो विमुञ्चत। अत आत्मा इति पदस्य देहपरत्वात् पर्यायत्वात् पर्यायत्वेन देहत्ववाचो विमुञ्चत एतदुक्तं भवति। स्थूल शरीर रूप देहांतर विषया देहत्ववाचो विमुञ्चत एतदुक्तं भवति। देह विविक्त आत्मज्ञानार्थं देहो मुमुक्षुभिर्ज्ञातव्यः। यदि देहम् आरभ्य सर्वो जनाः सर्वादौ आत्मानमेव तावत् श्रुति प्रमाणीकुर्वाणाः आत्मानमेव जानन्ति, किन्तु उपनिषत् प्रक्रियासु सर्वादौ भवति अन्नमयः। अन्नमयम् अविज्ञाय प्राणादिषु आंतर आत्मा पुरुषविधः तो एवं तत्र अन्नमयम् उपेक्ष्य साक्षात् प्राणात् वा मनोमयात् वा विज्ञानमयात् वा तत्र आरब्धुं न शक्यते। अतैव उक्तं देहस्तु न स्थूलो विवक्षितः। अन्यावाचो आत्मा देह विविक्त आत्मज्ञानार्थं देहो मुमुक्षुर्ज्ञातव्यः। देहस्तु न स्थूलो विवक्षितः आगमापायिनः ततो विवेकस्य सुज्ञानत्वात्। तो देह अत्र स्थूल देह नास्ति। स्थूल देह जन्मना पूर्वं नासीत्, मृत्युअनन्तरम् अपि नावशिष्यति। अतएव आत्मा स्थूल देह न भवति इति यावत्तु स्थूल देहं पुरस्कृत्य एव ज्ञातुं शक्यते। किंतु अव्याकृत देह सूक्ष्मो विवक्षितः। आत्मा यदि आत्मा शरीर आत्मा जीवे धृतौ देह तो देह इति पदेन तत्र केवलं स्थूल देह एव नास्ति, किंतु अव्याकृत सूक्ष्म देहश्च अत्र आत्मपदेन चकारेण स्थूल देहस्य व्यावर्तनं कृतम्। यदनुबन्धादनादिरयं संसारः प्रवर्तत इति तस्मात् प्रधानं द्विभुवाधारः इति युक्तं। जीवो वा स्यात् मनःप्राणसम्बन्धश्रवणात् न च जीवस्य प्राण न च जीवस्य न तु जीवस्य मनःप्राणैः उपकरणोपकरणी भावसम्बन्ध एव प्रसिद्धो न आश्रय आश्रयी भावः। अत्र प्राणस्य एव तत्र वायु इति पदेन ये इति पदवाच्यः प्राणस्यैव मुख्यत्वम् अत्र प्रतिपाद्यते। एव प्रसिद्धो नाश्रयाश्रयी भावः। इह तु आश्रयाश्रयी भाव एव प्रतीयते। द्यौ पृथिवी अंतरिक्षैः आश्रयाश्रयी भाववाचकैः न एव उत शब्देन उपात्तत्वात्। ये उत शब्दः कुतस्मादागतम्? अतः शब्दे उत शब्देन उत उपादुत अतः शब्देन उपात्तत्वं स्यात्। ओत शब्दस्य ओत शब्द स्वारस्यात् च इति वाच्यम्।
जीवोपकरणानां तेषां जीवदृष्टाय उत्पत्तिस्थितिकत्वेन तदाश्रितत्वव्यपदेशोपपत्तेः एषोरात्मा चेतसा वेदितव्यो यस्मिन् प्राणाः पञ्चधा सन्निवेश प्राणैश्चित्तं सर्वमूतं प्रजानां यस्मिन् विशुद्धे विभवति एष आत्मा इति मुण्डक एव अग्रे मनसः प्राणानां च अणुत्वलिङ्गोपस्थापित जीवाश्रयत्व प्रतिपादनात् च अन्यत् च अतएव जीवप्राणभृत् इति व्यवह्रियते। तो जीवपदस्य देह देह धृत आत्मा जीवे धृतौ देह इति आत्मा इति शब्दस्य जीव धृत देह इति एकैकं कृत्वा आत्म व्याख्यानं विधाय तदनन्तरं जीवः प्राणभृत् इति व्यवह्रियते। एवं च जीवे द्यौ पृथिव्यादि आयतनत्व व्यपदेशोऽपि युज्यते दिवादीनां तद्दृष्ट्या आयत्तत्वात्। यथा वा अरानाभौ समर्पिता एवं अस्मिन् प्राणे सर्वं समर्पितम् इति भूमविद्याया तस्य सर्वाधारत्व प्रसिद्धश्चेत् प्रसिद्धेः च इति शङ्काद्वय निराकरणार्थं सूत्रम् एकः अरा इव नाभौ अस्मिन् एवं प्राणे सर्वं समर्पितम् एकं भूमविद्यायां तस्य सर्वाधारत्व प्रसिद्धेश्च इति शङ्काद्वयम् अग्रिमेण सूत्रेण निराक्रियते नानुमानम् अतत्शब्दात् प्राणभृत् च। नानुमानं प्रधान विषये शंका में ये आत्मशब्दो ही न स्वरूपेण प्रधानम भक्ति अनुमानम तत्र प्रत्यक्षानुमानाभ्याम प्रत्यक्षम श्रुति ही अनुमानम स्मृति। तो अनुमानम अतत्शब्दात् अनुमानम अर्थात स्मृति शब्देभ्यः अतत्शब्दात् आत्मशब्दात् आत्मशब्दो ही न स्वरूपेण प्रधानम भक्ति नापि शरीरत्वेन शक्ति का भावात्। अस्य अग्रे श्वः विचारयिष्यामः। पौर्णमासी शशधर इव यः प्रस्फुरन् निस्तरङ्गम् चिद्व्योमस्फारनादो ऋषिविसरलसत् बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृतोङ्कारशूण्डक्रियादृक् दन्त्यास्योऽयं हठात्वः शमयतु दुरितं शक्तिजन्मा गणेशः। हाँ जी पंडित जी, भोवी भट्ट जी। जी स्वामी चरण। या किम् अधीतं किञ्चित् स्मर्यते? जी साहब। किं स्मृतम्? द्वादशात्मा रवि स्वाद्य साम्प्रतं प्रकाशार्णव रूपशिवस्य तरङ्गरूपतां शक्तेः प्रतिपादयन् कुलस्वरूपम् उद्घाटयन् शक्तिं स्तौत्। शक्तिः अत्र स्तूयते। शिवस्य शिवे उत्कृष्टत्वापकृष्टत्वनन्तरनम्य भावः अतएव स्तोता स्तुतीति भावः शिवेन संभवति। स्वप्रकाशात्मकत्वात् सद्वितीयत्वादिवर्ज्यत्वात्। तो अदैव स्तुतिः शक्त्यैरेव भवति, शक्त्या एव भवति, शक्तेरेव भवति। त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरिय तव वाचां त्वदीयाभिर्वाग्भिः तव स्तुतिः। शिवः क्व गतः? शिवस्य निस्तरङ्गायमानसमुद्रवत् स्वप्रकाशात्मकत्वात् तत्र तस्मिन् स्तुतिस्तोता इत्यादि भेदः न संभवति। यत्कुलं त्रिविधमं बतद्भवो यत्कुल त्रिविध पतत् यः प्रकाश उपलक्ष्यते महान् यः प्रकाश उपलक्ष्यते महान् तत्र यो निखिलकल्पितोर्णवः तत्र यो निखिलकल्पितोर्णवः त्वं यदूर्मिरसि कृत्य लालसा तं यदूर्मिरसि कृत्य लालसा। शोकस्य पूर्वार्धे प्रकाशस्य महतः प्रकाशस्य त्रिविधं कुलम् उपलक्षितम्। यः महान् प्रकाशः उपलक्ष्यते, तो महान् प्रकाशः कुतस्मात् जातः? यत् कुलं त्रिविधमं तद्भवम्। त्रिविधं कुलं, कुलं भवति, अकुलं भवति, कुलाकुलं भवति। कुलात् जातः, अकुलात् जातः, कुलाकुलात् यः
महान् प्रकाशः जायते तद्भवः नाम तद् अवच्छेदकत्वेन यथा वेलेव वारिधिमरुन्धे वेला भवति तटं तटस्य यथा तटः यथा किं नाम समुद्रस्य तरङ्गान् रुन्धे रोदयति एवमेव विमर्शशक्तिः विमर्शवेलया प्रकाशात्मा शिवः मर्यादितः तन्मर्यादितः तत्तेन स तु मेयकूटौ प्रावेशिकः अन्यथा परमेश्वरे विद्यमानमेयलक्षणं भेदः तत्र न भवति तस्मिन् प्रकाशे यदूर्मिभिः कृत्यलालसा उत्पत्ति स्थितिलय तिरोधान अनुग्रह इति कृत्य लालसया ये लालसा भवति केवलं यथा देव्याः किं भवति देवस्येष स्वभावोऽयम् आत्मकामस्य का स्पृहा आत्मकामस्य परमेश्वरस्य तत्र कृत्यलालसा न भवति कृत्यलालसा केवलं देव्याः एव भवति तो ऊर्मिः तादृशे अर्णवे निखिलकल्पिते अर्णवे स्वप्रकाश आत्मने स्वप्रकाशात्म परमेश्वरे या ऊर्मयः सन्ति निस्तरङ्गायमान निस्तरङ्गे समुद्रे तरङ्गाः ऊर्मयः भवन्ति इत्येत्या त्वं यदूर्मिरसि कृत्यलालसा या कृत्यलालसा अर्थात स्वातंत्र्य शक्ति एव स्वात्मानं ज्ञानेच्छा चित्परा इत्यादि रूपेण आत्मानं विभजति सा त्वं ऊर्मिः तस्य प्रकाश रूप सिन्धोः ऊर्मिभूता तरङ्गभूता भवति एव वर्तते तो तस्य तरङ्गायमान तरङ्गस्य किं प्रयोजनं तरङ्गः भवति सृष्ट्यादि पंचकृत्य इच्छया भव तस्मिन् शिक्षोन्मेषः एव तत्र ऊर्मिः इति पदेन निर्दिश्यते हे कुलार्णवेशी त्रिविधं मेयमात्र मितिलक्षणं कुलम् मेयं भवति कुलम् मात्र भवति अकुलम् अकुलं मात्र मानं मितिः भवति उभयोः ऐक्यम् कुलम् अकुलं कुलाकुलं मेयमात्रमेयलक्षणं यत् कुलं तच्चगास्ति त्रिभिः कुल अवयवैः अत्र कुल अवयवः अत्र भिन्नतया भव उत्पन्नो विव्यक्तो वा महान् प्रकाश उपलक्ष्यते सर्वैरवलोक्यते यद्यपि अत्र ग्रन्थकृता द्वितीय विमर्शोक्ताः कुलशब्दस्य त्रय एव प्रकारा उक्ता द्वितीय विमर्शे कुलशब्दः अत्र किं प्रोक्तम् अनेके अर्थाः सन्ति कुलं हि परमा शक्तिः लयोदयश्चित्स्वरूपस्तेन तत्कुलमुच्यते स्वभावे बोधममलं कुलं सर्वत्र कारणं सर्वकर्तृविभुः सूक्ष्मं तत्कुलं बलवर्णिनी कुलं शरीरमित्याहुः अकुलं शिवमुच्यते कुलं शक्तिरित्याहुः अकुलः शिव उच्यते सर्वेषां तु कुलं देवी सर्वं सर्वव्यवस्थितं तत्तेजः परमं घोरं शक्तिगोचरणं वीर्यं तत्कुलं विद्धि सर्वगं कुलं च परमानन्दः ये येषाम् आनन्देषु तत्र पञ्चविधा आनन्दाः भवन्ति तेषु परमानन्दः कुलं भवति कुलम् आत्मस्वरूपं तु इति कुलं शरीरमित्युक्तं ललितासहस्रनाम व्याख्याने कुलं सजातीय समूहः तो एवं कुलपदस्य यत्र क्वापि कुलपदं यादृशं व्याख्यातं तत्सर्वम् आहत्य अत्र सन्दर्भितं ग्रन्थकारेण अत्र जानामीति प्रमाता भान्दमनुभाति मितिः जगदमिति मेय त्रिपुट्या स कुलमेव संकेतितवान् कल्पसूत्र आगम बहिषूत्र पुराणादिषु अधस्तरं पदमम् आद्याचक्रं सुखनामागरं कुलशास्त्रं कुलपुस्तकं कुलदर्शनम् आचारः पतिव्रत्यादि पातिव्रत्यादि गुणराशिशीलो वंशः जनपदं कुलं कुलस्त्री कुलाचारः कुलपुस्तकानि तत्र सर्वं कुलपदेन निर्दिश्यते गृहं सजातीयगणः गोत्रं देहः रक्तं सहस्रदलकमलं सर्वत्र कुल इति पदस्य प्रयोगः दृश्यते पूर्वोक्त अर्थककुलपदात् सामान्यार्थे तद्धितप्रत्ययेन कौलम् इति पदं सिद्ध्यति दत्तात्रेयसंहितायां षट्चक्रकं कुलं पूर्वोक्तार्थ सद्भावे कुलकुंडलिनी
कुलकुण्डालया कौलो मार्गतत्पर सेविता इत्यस्य नाम्नां व्याख्यानावसरे कुलपदं कुलकुण्डलीपदम् इति समीचीनम् अतीव महता विस्तरेण प्रतिपादितं भास्कररायेन। कार्योपासकस्य कौल इति संज्ञा चिरात् प्ररूढा कौले। मूलाधारचक्रे सुखमनामार्गं कुलपदेन गृहीत्वा आधारपूजका कुलपूजका कौला इति उच्यन्ते। कौलमार्गे शरीरस्य सर्वतीर्थभूमित्वाद आधारचक्रस्थितपुण्डलिनी शक्तिरूप कालिया उपासक कौलोपासना रूपेण प्रसिद्धा इति शक्तिसंगमतन्त्रे तन्त्रमतमपि नोपक्षेणीय विचारेण त्रिपुट्यामेते सर्वेपि अर्था अन्तर्भवितुं शक्याः एते निखिलपदार्थाः संगृहीता समुद्रैव लक्ष्यन्ते। समुद्रस्य अनन्तपदार्थभाण्डागारत्वरूपेण कुल इति पदेन सम्पूर्णं निगृहीतं समाविष्टम्। तत्र निखिलोक्तपदार्थानां सन्निहितत्वात् तद् यतः कृत्यलालसा कार्यव्यापारसंलग्ना समुत्सका च त्वं कूर्मिरूपा असि। पक्षान्तरेण कार्यसञ्चालनाधिकृता शक्तिरेव मानीय अरणवस्तु स्वरूपेण अवस्थितिः सर्वाधारभूमित्वेन वर्णितोऽपि निष्क्रियः ज्ञानः इति निष्कलनिराभासचिद्रूपतया अवस्थापितः प्रकाशमात्रतया पूर्णत्वमेव कर्तृत्वविरहादिति प्रकाशविमर्शरूपता शिवशक्त्योः साधुनिर्वाहिता विलसति। अथेदानीं सृज्यमानसङ्घ्रियमाण रूपविश्वद्वयमुदरे निदधति। विश्वद्वयं स्थूलं सूक्ष्मं च उदरे निदधति शक्तिलहरी सादृश्यं भजत इति तथ्यं प्रकटयन् शिवाम्बुधेर्लहरीत्वं शक्तेः साभिप्रायकम् इति साधयति। तो उभयोः अविनाभावः। समुद्रात् तरंगात् समुद्रः भिन्नं नास्ति और समुद्रात् ऊर्मयः रश्मयः भिन्नाः न सन्ति। अत एव उन्मिषन्निमिषदप्युतद्वयं विश्वमेतदुदरे धृतं यया सा त्वमम्बलहरी शिवाम्बुधे संप्रकटनग्रहोन्मुखी। सात्वमंबलहरी शिवाम्बुदे क्षेप संप्रकटन ग्रहोन्मुखी। शिवाम्बुधे हे अम्ब त्वं शिवाम्बुधे सा लहरी कीदृशी लहरी या उन्मिषत् और निमिषत् अपि द्वयं विश्वम् एतदुदरे त्वया धृतम्। तो उन्मिषत् ये तत्र तंत्रसाररीत्या भवति उन्मेषः उन्मिषत्ता उन्मेषः उन्मिषन् उन्मिषितम् उन्मेषः। एवं उन्मेषस्य अपि बहुविधाः तत्र चत्वारि दशाः सन्ति। उन्मिषत् उन्मेषः निमेषः। अत्र उन्मेष इति पदेन शिक्षोन्मेषः निमेष इति पदेन संहारनिमेषः। उभयोः एतद् विश्वं त्वया उदरे धृतम्। अर्थात प्रलय सुषुप्ति साक्षिणी और सृष्टि जागृत साक्षिणी या वृत्ति ही सा वृत्ति ही भगवत्याः स्वरूपिणी सा वृत्ति ही संपूर्णं विश्वं स्व उदरे विभर। उन्मेषात् पूर्वं यदि शिक्षा बीजम न स्यात् सृष्टि बीजम न स्यात् और निमेषात् ऊर्ध्वं यदि सृष्टि बीजम एकांततः नष्टं तर्हि उन्मेषः न स्यात्। यदि उन्मेषात् अनन्तरम् उन्मेषात् पूर्वं निमेषात् पूर्वं बीजरूपेण विश्वस्य स्थितिः न स्यात् तो किमपि न कस्यापि उन्मेषः न स्यात् और उन्मेषाभावे निमेषः अपि न स्यात्। अतएव उभयविधं द्वयं विश्वम् एतत् हे भगवती त्वया उदरे धृतम्। श्रवणं संभवति न वा? स्पष्टं भवति। सा त्वम् अम्ब शिवाम्बुधेः लहरी। शिवे स्वयं उन्मेष निमेषाणां तत्र अवकाशः नास्ति। शिवाम्बुधेः लहरी भूता क्षेप संप्रकटन ग्रहोमुखी। क्षेपः भवति कालः कालः न
क्षेपः सृष्टिः, सृष्टिः क्षेपः। क्षेपसम्प्रकटनं क्षेपः भवति सृष्टिशोन्मेषः, सम्प्रकटनं भवति अभिव्यक्तिः, तत्र उन्मेषस्य और ग्रहोन्मुखी ग्रह तस्य संहारः। क्षेप प्रकटनयोर्ग्रहे ज्ञान यद्वा क्षेपः सृष्टिः और संप्रकटनं स्थितिः तयो ज्ञानम् उन्मुखी समुद्यत भावेन तत्परा शिव एव एवाम्बुधिः समुद्रः तस्य शिवस्य लहरी बीची अर्थात आद्या भगवती वर्तते। अत्र उन्मेष निमेषौ सृष्टिसंहारार्थौ तौ स्थिति निग्रहानुग्रह इत्यवशिष्ट कृत्यत्रयस्य अपि उपलक्षण भूतौ। गुप्तार्थ प्रयोगे यस्योन्मेष निमेषाभ्यां जगत प्रलयोदयौ प्रभवाप्ययौ इति लिखितं वर्तते। मृगेन्द्रागमे मलपरिपाकतारतम्यापेक्षया बोध अनरहान् बोधयन् रोध अनरहान् रुन्धन् कर्मिणां कर्मणि परिणामयन् मायाशक्तिश्च प्रसवाभिमुखीः कुर्वन् सर्वं चिदचित्तत्वभावभूतभुवनात्मकं यथावत् अवलोकयन् आस्ते। मुक्तावस्थायामपि तथापि तद्वद् पञ्चकृत्यानि करोति प्रभवः सृष्टि अप्ययः संहारः। स्वापेप्यास्ते बोधयन् बोधयोगाद् योग्यान् रोध्यान् रुन्धन् पाचयन् कर्मि कर्म मायाशक्तिर्व्यक्तियोग्या प्रकुर्वन् पश्यन् सर्वं यद्यथा वस्तु जातम्। यद्यथा वस्तु जातं परमवस्तूनां पारमार्थिकं स्वरूपं पश्यन् स्वापे अपि आस्ते बोधयन्। यदि भगवती स्वयं प्रसुप्ताः तर्हि जनान् कः बोधयिष्यति। स्वापेपि आस्ते बोधयन् बोधयोग्यान्, ये बोधयोग्यान् जनान् तान् स्वापेपि सर्व ये या निशा सर्वभूतानां वर्तते भविष्यति जिस तस्यां जागर्ति संयम यस्यां जागर्ति भूतानि सा निशा पश्यतो मुने। स्वापेपि आस्ते बोधयन् बोधया सा निशा पश्यतो मुनेः यः मुनिः तत्त्वदर्शा मुनिः स यत्र सर्वो जना स्वच्छन्दनमनितादि विषयेन्द्रियसन्निकर्षण्य भोगेषु अवहितः वर्तते तत्र योगी स्वपिति। स्वापेपि आस्ते बोधयन्, स्वापेपि आस्ते बोधयोग्यान् अनुगृह्यान् बोधयन् आस्ते। रोध्यान् रुन्धन्, ये तत्र अनरहाः सन्ति मलादि सम्पृक्ताः ते एवं न जानीयुः इति कृत्वा तान् रुन्धति निवारयति। पाचयन् कर्म कर्मीणां कर्मफलं पाचयति वितरति। मायाशक्तिः व्यक्तियोग्याः प्रकुर्वन् पश्यन् सर्वं तद्यथा वस्तु जातम्। ये अतीव शोभनं वर्तते श्लोकः मृगेन्द्रागमे मृगेन्द्रतन्त्रे। तो क्षेपः पूर्वमुक्तः प्रकाशज्ञाने तत्परतया शक्तिकर्तृकत्वं सकलपशूनां तत्तत् कर्तव्यजातस्य प्रबोधनमान्तरदशायामपि देदीप्यमानं सङ्केत्यते। अम्बुधौ लहरी सञ्चारः शाश्वतः स्वाभाविक इत्यनेन बाह्याभ्यन्तरे सर्वदैवोन्मेष निमेषोपलक्षित सर्वदेवा दैव अत्र मन्ये इन्द्रियव्यापारपेक्षया उन्मेष निमेषोपलक्षित पंचकृत्यानि सन्ततानि एव सन्ति। तर्हि एव अस्माभिः मङ्गलाचरणे किं पठ्यते? शिवाय सततं पंचकृत्यपरायणः। अत्र किम् उक्तम्? उन्मेष निमेषोपलक्षित पंचकृत्यानि सन्ततानि एव सन्ति। अतः उन्मेष निमेषवद् विश्वधारण दक्षा त्वं शिवार्णवस्य अर्थात लहरी त्वम् अंगीकृत्य स्वीयं विमर्शात्मकं कर्तृत्वं सर्वदैव सर्वत्रैव वितन्वती प्राणिनः क्षिप्तता निवृत्तैः चेष्टते चेष्टसे इति अहो भवत्याः प्राणोद्धार कर्मणि व्यासंगः। ये व्यासंगः भवति व्यसनं भवत्याः प्राणोद्धार कर्मणि यद् व्यासंगः तत् एवं विधा वर्तते
कि स्वयं निस्तरङ्गस्य शिवस्य लहरी त्वम् अङ्गीकृत्य विमर्शात्मक भूत्वा यदि अनुगृह्यान् किम् अनुगृह्णात् एतादृशी उद्यन्त्रिता त्वयैव उपलक्ष्यते नान्यत्र इति भवादृशी भवा भवेत्येव इति वक्तुं इति कः वक्तुं पार्यते नान्यत्र इति भवादृशी भवितुं काते स्तुतिस्तव्यपरा अपरा का उक्तिः तव स्तुतिस्तव्यपरा का अपरा उक्ति न कापि इत्यर्थः इदानीं निरुपद्रवस्य बृहतश्चैव विषयोन्मुखत्वं सफलम् इति ब्रुवन् शत्रुसत्ये सुखोपगमो दुःशक इति सिद्धान्तयन् शक्तेः चिदानन्दमयत्वं प्रतिपादयति तो निरुपद्रवस्य बृहतश्चैव विषयोन्मुखत्वं सफलम् बृहतश्चैव ये केषाञ्चित् विषयोन्मुखत्वं सफलम् इति एतावता प्रोक्तं तत्र विषयोत्तं करणेन्द्रियैः सकलविषयान् भुञ्जानः तत्र विषय इन्द्रियैः विषयोपलब्धिरस्तु इति आवाहनम् इति आगमोपचोभिः तत्र एकान्ततः विषयेन्द्रियसन्निकर्षस्य विच्छेदः न इच्छन्ति आगमिकाः किन्तु विषयोन्मुखत्वे सति अपि यदि तत्र प्रसरः आत्मनः शिवात्मैक्य विच्छेदरूप उपद्रवः यदि तत्र न स्यात् तो इति ब्रुवन् तर्हि एव साफल्यं तादृशं साफल्यं शत्रुसत्त्वे सुखोपगमो दुःशक इति सिद्धान्तयन् शक्तिः चिदानन्दमयत्वं प्रतिपादयति यः परो निरुपसर्गतः परः परो निरुपसर्गतः परः स्यान्महान् अपि च केवलः शिवे स्यान्महानपि च केवलः शिवे उत्तरं च विषयोत्सवस्तदा उत्तरं च विषयोत्सवस्तदा आनन्द उल्लसति चिद्घनासि तत् आनन्द उल्लसति चित्घनासि यत् तु यत् चिद्घनासि तत्र विषयोत्सवेऽपि आनन्दः आगमिकानां मधुमांसलोल्लासः इति कथयति कः महेशानन्दनाथः महेश्वरानन्दनाथः मधुमांसलोल्लासः जगदीपानकृतोल्लासः तत्र एकान्ततः विषयेन्द्रिय रसवर्ज्यापि रसवर्ज्यम् अपि रसोऽप्यस्य परं दृष्ट्वा निवर्तते केवलं रसनेन्द्रिययोः विच्छेदे सति एव कार्यं न स्यात् इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् कः नाम निवारयितुं शब्दस्य श्रोत्रयोः शब्दग्राहकत्वं नेत्रयोः रूपग्राहकत्वं और त्वगिन्द्रियस्य स्पर्शग्राहकत्वं घ्राणेन्द्रियस्य गन्धग्राहकत्वं कः निवारयितुं शक्नोति यस्य इन्द्रियस्य यः व्यापारः तत् प्रसक्तिर्भविष्यति तस्य विषेन्द्रियजन्य विषयाणाम् अपि उपलब्धिर्भविष्यति किन्तु परं दृष्ट्वा निवर्तते परं दृष्ट्वा कथं निवर्तते अत्र विषयानन्दस्य परमानन्दस्य आवारकत्वं विषयानन्दस्य भवितुं न शक्नोति तान्त्रिकाणाम् आगमिकानां मते तर्ह्येव आवारकत्वं न भवति यतोहि तत्र परमानन्दे परमतायाः विवच्छेदः स्यात् अत्र यदापि न्यूनत्वे सति परमानन्दत्वम् एव परमत्वम् एव नावशिष्यति अतैव विषयेन्द्रियजन्यसन्निकर्षस्य विषयेन्द्रियजन्य तत्र सप्तस्पर्शरूपरसादिजन्यस्य आनन्दस्य परमानन्दस्य आवारकत्वं तद्विपरीते शब्दस्पर्शरूपरसजन्य विषयेन्द्रियसन्निकर्षजन्य सच्चन्दनुवनितादीनां परमानन्दस्य आवारकत्वं तर्ह्येव न भवति यतोहि परमानन्द एव एतेषां रूपेण अभिव्यङ्ग्यते उभयत्र वर्तते असङ्गतिः विषयानन्दस्य परमानन्दस्य आवारकत्वं परमानन्दस्य विवच्छेदकत्वभिया तत्र न स्वीक्रियते येभ्यः वेदान्तिप्रवृत्तिभिः और परमानन्दस्य आवारकत्वं विषयेन्द्रियसन्निकर्षस्य तत्र विषयेन्द्रियाणां आनन्दस्य परमानन्दस्य आवारकत्वं तर्ह्येव न स्वीक्रियते यतोहि विषयानन्दस्य आनन्दः अपि तस्यैव
तत्र कः प्राण्यात् कः जीव्यात् यत् एष आकाश आनंद न स्यात्। तो एवं परमानंदे सति एव सच्चिदानंदमनिदादिषु आनन्दस्य यद्यपि आभासः विषयानन्दस्य फल्गुत्वात् तुच्छत्वात् तत् सादृश्यं नास्ति, किन्तु तर्हि एव तस्य आनन्दत्वं, यतो हि परमानन्दस्य तत्र तस्मिन् प्रतिबिम्बत्वं वर्तते। अत एव उभयथापि सच्चिदानंदमनिदादिजन्यस्य आनन्दस्य परमानन्दस्य आवारकत्वं न सिद्ध्यति। अत एव उक्तं महाकविना विषयोत्सवः उत्तरञ्च विषयोत्सवस्तदा आनन्द उल्लसति चिद्घनासि यत्। यतो हि त्वं चिद्घना तर्ह्येव चिदनुरूपम् आनन्दस्य उल्लासः भवति। अस्य अग्रे श्वः विचारयिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम। पंचकृत्यविदायिने चिदानन्दघनस्पात्मा परमार्थाववास नम्यन्ते स्वामी के नारायण।